योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन कृपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। एतावत्पर्यन्तम् आद्यन्तवदेकस्मिन् इति सूत्रस्य अभावसम्पादनाङ्गत्वेन परिभाषान्तरं मनसि निधाय विचारविमर्शः कृतः। व्यपदेशिवदेकस्मिन् इति वचनं कर्तव्यम् इति प्रश्नं च कृत्वा व्यपदेशिवद्भावो न वक्तव्यः स च लोकन्यायेनैव सिद्धः इति लोकन्यायमाश्रित्य व्यपदेशिवद्भावस्य अकर्तव्यत्वेन साधितम्। अर्थात् नूतनतया अयं न्यायः कर्तव्यो नास्ति, लोकत एव इदं सिद्धं भवति इति। तत्र उदाहरणानि लोकव्यवहारस्य दर्शितानि बहूनि। तत्र उदाहरणेषु विप्रतिपत्तयः अपि दर्शिताः। ततः परं बहुषु पुत्रेष्वेतदुपपन्नं भवति इति एकपुत्रन्यायमादाय विचारः उपस्थापितः। ततः परम् असूतायाम् अशोष्यमाणायाम् इति एकं, तेन सह अनेत्य अनाजिगमिषुलाः इति उदाहरणेन च प्रथमशब्दस्य प्रयोगः प्रथममागमनम् इत्यादि प्रयोगवत् व्यपदेशिवद्भावः लोकसिद्ध एव भविष्यति इत्युक्तम्। इतः परं सूत्रप्रत्याख्यानं वार्तिककारेण क्रियते। अत्र कश्चन अंशः मनसि स्थापनीयः। सूत्रकाराणां मते सूत्रमस्ति, वार्तिककारस्य मते सूत्रं नापेक्षितं, भाष्यकारस्य दृष्ट्या पुनः सूत्रम् अपेक्षितम् इति। अत्र वार्तिककार भाष्यकारयोर्मध्ये विप्रतिपत्तिरस्ति। परन्तु किञ्चित् तत्रापि द्रष्टव्यं, भाष्यकारः किमर्थं सूत्रम् अपेक्षितम् इति वदति। सर्वात्मना सूत्रम् अपेक्षितमेव इति भाष्यकारस्य आशयो वा, अथवा अपेक्षितं परन्तु अपेक्षितमेव इति नियमः नास्ति इति भाष्यकारस्य आशयो वा इति तावत् द्रष्टव्यं भवति। अस्तु, तत्र आरभ्यते आद्यन्तवद्भावश्च शक्यो वक्तुम् इति प्रत्याख्यानाधिकरणम् आरभ्यते। आद्यन्तवद्भावश्च शक्यः अवक्तुम्, अवक्तुम् इत्युक्ते न शासनीयः, अत्र नापेक्षितः सः, कथम् इति प्रश्नः। कथमिति प्रश्ने तत्र वार्तिककारः किञ्चित् विशेषरूपेण उत्तरं प्रयच्छति। अपूर्वानुत्तरलक्षणत्वादाद्यन्तयोः सिद्धमेकस्मिन् इति रूपेण। अपूर्वानुत्तरलक्षणत्वादाद्यन्तयोः सिद्धमेकस्मिन्, सिद्धमेकस्मिन् आद्यन्तवद्वचनं पुनस्तद्वक्तव्यं नास्ति इति वार्तिककारस्य आशयः। यतो हि पूर्वं वार्तिककारेण किं प्रतिपादितं, सत्यन्यस्मिन् एव आद्यन्तभावौ प्रवर्तेते, अतः यस्मात् पूर्वं नास्ति परोऽस्ति सः भवति आदिः, यस्मात् परो नास्ति पूर्वः अस्ति स भवति अन्त्यः इति एवं रूपेण एतौ द्वावपि इतर अपेक्षौ इति रूपेण पूर्वं वार्तिककारेण निर्वचनं कृतं। तत्र दृश्यते चेत् किमर्थम् आद्यन्तवद्भावः वक्तव्यः इति प्रश्नस्य उत्तराङ्गत्वेन एतदेव वार्तिकं तत्र दृश्यते। अतः तद् वार्तिकानुरोधेन पूर्वं तावत् पश्यतः, सत्यन्यस्मिन्नाद्यन्तवद्भावाद् एकस्मिन्नाद्यन्तवचनम् इति वार्तिकं व्याख्याय तन्निरूपणावसरे कथमुक्तम्, इतरस्मिन् सत्येव आद्यन्तभावः प्रवर्तते, एकस्मिन् अपरः कश्चित् नास्ति इति कृत्वा आद्यन्तभावः भवितुं नार्हति इति निरूपणं कृतम्। ततः परं परन्तु इदानीं किं वक्ति वार्तिककृत् इत्युक्ते अपूर्वानुत्तरलक्षणत्वादाद्यन्तयोः सिद्धमेकस्मिन् इति किञ्चित् उत्तरान्तरं घटयति। किं तत् इति प्रश्ने अत्र विवरणमस्ति। अपूर्वलक्षणः आदिः, अनुत्तरलक्षणो अन्तः इति। भोः, यस्मात् पूर्वमस्ति परं नास्ति सः भवति अन्तः, यस्मात् परमस्ति पूर्वं नास्ति स भवति आदिः इति पूर्वमुक्तमासीत्। परन्तु इदानीं तथा न, इदानीं किञ्चित् अन्यदेव वदति। किं वक्तुमिच्छति इत्युक्ते सम्पूर्णतया, सम्पूर्णतया इत्युक्ते यदि पूर्वः परः वा कश्चित् नास्ति अथापि आद्यन्तवद्भावस्तु वक्तुं शक्यः इति वन् निरूपणं करोति। अर्थात् तर्हि आद्यन्तशब्दस्य कः अर्थः? आदिशब्दस्य अयमर्थः, अस्मात् कोऽपि पूर्वः नास्ति इति। परः अस्ति वा न वा इति चिन्तनीयं नास्ति, अस्मात् पूर्वः नास्ति इति एतावन्मात्रेणेव अयमादिर्भवति इति।
एवमेव अन्तशब्दस्य कः अर्थः? अस्मात् परः कश्चित् नास्ति इति एतावन्मात्रेण अयमन्त्यो भवति। पूर्वः अस्ति वा न वा एतन्न चिन्त्यते। परः नास्ति इति एतावन्मात्रेण अयमन्त्यो भवति इति व्यवहारः भाष्यकारेण दर्श्यमानः अस्ति। अतः कथं निर्वचनं कुर्वन्नस्ति पश्यन्तु। तत्र यस्मात् पूर्वन्नास्ति किम् अनुत्तरलक्षणोऽन्तः इति एतच्च एकस्मिन्नपि भवति अनुत्तरलक्षणत्वात्। अनुत्तरलक्षणः अन्तः, अपूर्वलक्षणः आदिः। इतः पूर्वन्नास्ति इति कृत्वा अयमादिर्भवति, इतः परो नास्ति इति कृत्वा अयमन्तो भवति इति अयं व्यपदेशस्तु एकः अस्ति चेदपि कर्तुं शक्यते। द्वौ अपेक्षितावेव इति कोऽपि नियमः नास्ति। सत्यं खलु? एक एव अस्ति चेदपि इतः पूर्वं नास्ति कश्चित्, एक एव अस्ति चेदपि इतः परं नास्ति कश्चित्, तस्माद् आद्यन्तवद्भावः सिद्धः भवति। अतः अपूर्वानुत्तरलक्षणत्वात् एतस्मात् कारणात् एकस्मिन्नप्याद्यन्तावदिष्टानि कार्याणि भविष्यन्ति। अतः नार्थः आद्यन्तवद्भावेन। अतः आद्यन्तवदेकस्मिन् इति सूत्रं नैव अपेक्षितम् इति वार्तिककारेण सूत्रमिदं प्रत्याख्यातम्। परन्तु अग्रे भाष्यकारः वदति प्रत्याख्यानसम्भवभाष्यम् असम्भवभाष्यं प्रत्याख्यानासम्भवभाष्यम् इति अतः लिखितमस्ति। गोनर्दीयस्त्वाह, गोनर्दीयशब्दः गोनर्ददेशे भवः गोनर्दीयः, तस्मादयं भाष्यकारः गोनर्दीयशब्देन उच्यते। स्वात्मानं भाष्यकारः गोनर्दीय इति शब्देन व्यवहारं करोति। अतः गोनर्दीयस्त्वाह इति सत्यमेव तत्, सत्यमेव तत्। किं सत्यं? सचित्वन्यस्मिन् इति। भोः एतदस्ति सत्यं भवता यदुक्तं, परन्तु कदा एतत्? यस्मात् पूर्वो नास्ति सः आदिः, यस्मात् परो नास्ति सः अन्तः, एतावदेव स्वीकृत्य कथं व्यवहर्तुं शक्यते? कदा व्यवहर्तुं शक्यते इत्युक्ते सति तु अन्यस्मिन् इति भाष्यकारः अभिप्रेति। वार्तिककारः अन्यः नास्ति चेदपि आद्यन्तवद्भावः सिद्धः एव अस्ति इति उक्तवान् वार्तिककारः। भाष्यकारस्तु अन्यः अस्ति चेदेव आद्यन्तशब्दः प्रयोक्तुं शक्यः इति व्यपदेशं करोति। तर्हि कः आशयः? विरोधः खलु सञ्जातः इति प्रश्ने तत्र लिखति पश्यतः। कैयटः सम्यक् लिखति, यद्यपि लौकिकेन व्यपदेशिवद्भावेन आद्यन्तव्यपदेशः एकस्मिन्नपि सिद्ध्यति, तथापि गौणत्वात् कार्येण न भवितव्यमिति तस्य भ्रान्तिः स्यात् तं प्रति योगोऽयम् आरब्धः। तर्हि यस्तावत् मंदबुद्धिः सम्यक् अवगन्तुं न शक्नोति, बोधमाप्तुं न शक्नोति, तदर्थम् अयं योगः अपेक्षितः। अपेक्षित एव इति नाशयः। तदर्थं यः मंदबुद्धिः तदर्थम् अपेक्षितः इति सूत्रस्य अपेक्षापि भाष्यकारेण स्थापिता। परन्तु एतद् विवेचनेन किं ज्ञायते? व्यपदेशिवदेकस्मिन् इति परिभाषां स्वीकृत्य अवश्यम् अस्माभिः किं कर्तुं शक्यते? सूत्रमिदं त्यक्तुं शक्यते इति रूपेण। ततः परं किमस्ति? सूत्रप्रयोजनाधिकरणं। सूत्रप्रयोजनाधिकरणम् इत्युक्ते सूत्रम् अस्तु वा मास्तु वा इति विचारः कृतः, त्यक्तश्च। परन्तु पुनः चिन्तनं करोति, यदि सूत्रं स्वीक्रियते, अस्तु वार्तिकं तद् मास्तु, अथवा परिभाषा या स्वीकृता सा मास्तु व्यपदेशिवदेकस्मिन् इति, सा नास्ति इति चिन्त्यतां, तस्य अभावे वा सद्भावे वा एतस्य सूत्रस्य किं प्रयोजनं? सूत्रस्य उपयोगः कः इति चिन्तनं करोति। कानि पुनरस्य योगस्य प्रयोजनानि इति। कानि पुनरस्य योगस्य प्रयोजनानि इति पृष्टे उदाहरणैः प्रयोजनानि दर्शयति वार्तिककृत्। आदित्वे प्रयोजनं प्रत्यय निदाद्युदात्तत्वे, प्रत्यय निनिदाद्युदात्तत्वे निनित्यादिर्नित्यम् इति विधीयमान स्वरेषु आद्युदात्तत्वे प्रत्ययविधौ आद्युदात्तत्वे च प्रयोजनम् आदिग्रहणस्य, अर्थात् आदिर्निटुडवः इत्यत्र एकस्मिन् आदिवद्भावस्य प्रयोजनमस्ति इदं। किं प्रयोजनं? प्रत्ययस्य आदिरुदात्तो भवति इत्युच्यते। प्रत्ययस्य आदिरुदात्तो भवति। प्रत्ययस्य आदिः इत्युक्ते प्रत्ययः इत्युक्ते एतावान् बृहत्, तस्य प्रथमः भागः आदिर्भवितुम् अर्हति।
तर्हि प्रत्ययस्य आदिः इति कथनीयं चेत् प्रत्ययः वर्णद्वयवान् वा वर्णत्रयवान् वा भवेत् तत्र यः प्रथमः भवति सः आदिरिति वक्तुं शक्यते तस्मात् तादृशप्रदेशे एव प्रत्ययः परश्च आद्युदात्तश्च इति सूत्रेण यद् आद्युदात्तत्वं विधीयते तत्र वर्तेत कुत्र कर्तव्यं तैत्तिरीयः इति उदाहरणं दत्तम् तत्र कर्तव्यम् इत्यत्र तव्यप्रत्ययः तैत्तिरीयः इत्यत्र तित्तिरिशब्दात् छप् प्रत्ययः वा तत्र तैत्तिरीय इति रूपं भवति तर्हि ईय इति वर्तते तत्र प्रत्ययभागः यः अस्ति सः एकवर्णात्मकः नास्ति वर्णद्वयं वा ततोप्यधिकं वा वर्तते अतः तस्य आदिः इति व्यपदेशः कर्तुं शक्यते सत्यं खलु आदिरुदात्तः इति वक्तव्यं प्रत्ययस्य आदिः इति व्यपदेशः कर्तुं शक्यते यथा पूर्वमपि एकम् इदानीं शिवलिङ्गः वर्तते शिवलिङ्गस्य मुखम् इति वक्तुं शक्यते वा तद् केवलमेवं शिला लिङ्गमेव वर्तते तत्र कुत्र अस्ति मुखम् इति प्रश्नः भवति तद्वदिदानीम् एक एव वर्णः अस्ति चेत् आदिः अन्तः वक्तुं न शक्यते परन्तु तव्यत् इत्यादि प्रत्ययेषु वक्तुं शक्यते तत्रैव स्यात् इह न स्यात् कुत्र औपगवः कापटपः इत्यत्र न स्यात् अत्र अण् प्रत्ययः अण् प्रत्यये अ इति केवलम् अवशिष्यते अ इत्येव प्रत्ययः अ इति प्रत्ययस्य आदिः भवितुं नार्हति अ इति प्रत्ययः एव अतः अत्र इदानीम् आद्युदात्तत्वं यद्विहितं प्रत्ययः परश्च आद्युदात्तश्च इत्यनेन तृतीयाध्यायस्थ अधिकारसूत्रेण यद् आद्युदात्तत्वं विधीयते तन्न प्राप्नोति अतः आदिग्रहणं सूत्रे अपेक्षितम् आदिवचनस्य इदं प्रयोजनम् इति एकं प्रयोजनम् उक्तम् द्वितीयं किं प्रयोजनं ञनित्यादिर्नित्यम् इति इहैव स्यात् किम् अहिचुम्बकायनिः आग्निवेश्यः गार्ग्यः कृतिर्हि इत्यत्र न स्यात् इति वदति तत्र किमस्ति अहिचुम्बकायनिः इत्यत्र किं भवति तत्र प्रत्ययः किञ्चित् दीर्घः प्रत्ययः फिञ् प्रत्ययः स्वीक्रियतां फिञ् प्रत्ययः भवति चेत् तदा किं भवति फिञ् प्रत्ययस्य आदेशः भवति एतत् तद्धितपाठकाले किञ्चित् उक्तमासीत् मया पूर्वं फिञ् प्रत्ययः भवति चेत् आयनीयः पठकचघां प्रत्ययाधीनाम् इत्यनेन आयन् इत्यादेशः भवति तर्हि प्रत्ययस्य स्वरूपमस्ति आयनि इति तर्हि आयनि इति प्रत्यये यः आदिः आकारः सः उदात्तः भवति इति वक्तुं शक्यते तस्मात् एवमेव आग्निवेश्यः इत्यत्रापि एवमेव यन् प्रत्ययः स्यात् तदानीं तत्रापि एतद् वक्तुं शक्यते परन्तु गार्ग्यः कृतिः इत्यत्र कथं वक्तव्यं गार्ग्यः इत्यत्र गर्गादिभ्यो यन् इत्यनेन यन् प्रत्ययः एवमेव कृतिः इत्यत्र इन् प्रत्ययः तत्र इदानीं न प्राप्नोति नित्यादिर्नित्यमित्यनेन आद्युदात्तत्वम् अतः आदिग्रहणं कर्तव्यम् इति एकं प्रयोजनं वदति अतः आदित्वे प्रयोजनं प्रत्ययोदात्तत्वे इत्युक्तं ततः परं पुनः आदिग्रहणस्यैव प्रयोजनानि वदन् गच्छति वलादेरार्धधातुकस्य इट् प्रयोजनम् आदिग्रहणस्य वलादेरार्धधातुकस्य इट् प्रयोजनं किं वदति आर्धधातुकस्य इट् वलादेः इति वदति आर्धधातुकस्य इट् वलादेः इति कथनसन्दर्भे वलादि इति कथितमस्ति वलादि इत्युक्ते वल् वर्णः आदिः यस्य आर्धधातुकप्रत्ययस्य सः आर्धधातुकप्रत्ययः वलादिप्रत्ययः इति वक्तुं शक्यते यथा उदाहरणार्थम् इदानीं तव्यत् इति प्रत्ययः अस्ति अथवा स्य इति प्रत्ययः अस्ति अत्र वल् वर्णः वल् इत्युक्ते केवलं हकारं किं यकारं त्यक्त्वा अन्ये सर्वे व्यञ्जनवर्णाः वल् मध्ये आयान्ति केवलं यकारः न भवति अतः अन्ये सर्वे व्यञ्जनवर्णाः आयान्ति तादृशव्यञ्जनवर्णः आदिः एष यस्य आर्धधातुकस्य इति वक्तव्यं तर्हि इदानीं कर्तव्यम् इत्यादौ यः प्रयुज्यते तव्यत् अत्र इडागमो न भवति एवं हरिष्यति करिष्यति इत्यादौ यः स्य प्रत्ययो वा भवति तस्य प्रत्ययस्य इदानीम् आर्धधातुकत्वम् अस्ति तेन सह वलादित्वमपि अस्ति तस्मात् किं भवति इडागमः भवितुमर्हति परन्तु जोषिषत् मन्दिषत् इत्यत्र न प्राप्नोति यतो हि तत्र सिच् वर्तते जोषिषत् इत्यत्र सिच् वर्तते सिच् मध्ये स् इति केवलम् अवशिष्यते अन्यत् किमपि नावशिष्यते स् इति केवलं यथा पूर्वं सिप् जातः आसीत्
लेटि प्रयोजनम् इति किञ्चित् कथनकाले तत्र सिप् जातः आसीत्। एवमत्र सिच् वर्तते। पूर्वं तावत् सिब्बहुलं लेट् इति सिब् उक्तः आसीत्। अत्रापि सिपापि वक्तुं शक्यते। तर्हि तत्र प्रत्ययः यः वर्तते सः स इति केवलम् अवशिष्यते। तर्हि सु इति यः प्रत्ययः सः वल् वर्तते, न तु वलादिः इति वक्तुं शक्यम्। सः केवलं वल्, न तु वलादिः। वलादिः इति बहुव्रीहिसमासः। वल् आदिः यस्य सः इति वक्तव्यम्। अतः अत्र वल् एव अस्ति, वलादिः कोऽपि नास्ति इति कृत्वा पुनः जोषिषत् इत्यत्र अर्धधातुकस्येड्वलादेः इत्यनेन इडागमो न स्यात् इति क्लेशः इति वदति। तदर्थमिदं सूत्रं वक्तव्यं। जोषिषत् इति लेट् इति व्यपदेशः कृतः। लेट् चेत् तस्मात् तत्र सिप् भवति इत्येव वक्तव्यं, स्विच् न। लेटि सिप् बहुलं लेटि इत्यनेन लेटि सिप् इति कश्चन प्रत्ययः भवति, स च आर्धधातुकः। अग्रे यस्मिन् विधिस्तदादित्वे प्रयोजनं वक्ष्यति। यस्मिन् विधिस्तदादावल्ग्रहणे इति तस्मिन् क्रियमाणे अचिष्णुधातुभ्रुवां युवोर्यङ्वङौ इहैव स्यात्। श्रियः ब्रुवः श्रियौ ब्रुवौ इत्यत्र न स्यात् इति वदति। अचिष्णुधातुब्रुवां वियोर्यङ्मङौ इति सूत्रं किं वदति? अजादौ प्रत्यये परतः इवर्णो वर्णान्तधातोः स्नु प्रत्ययान्तस्य भ्रू इत्येतस्य च इयङ् वङ् भवतः इति वदति। तत् त्यज्यताम्। तस्मिन् सूत्रे किम् उच्यमानमस्ति? अजादि इति उच्यमानमस्ति। अजादिः इत्यस्य कः अर्थः? अच् आदिः यस्य सः, सः अजादिः इति वक्तुं शक्यते। तर्हि सः कः प्रत्ययः? अजादिप्रत्ययः कः इति प्रश्ने इदानीं शस् प्रत्ययः अजादिः, एवमेव जस् इति प्रत्ययः अजादिः, ङस् प्रत्ययः अजादिः। तत्र अस् अस् इति अवशिष्यते। अ इति अकारः आदौ अस्ति इति कृत्वा अजादिः भवितुम् अर्हति। परन्तु यस्तावत् केवलवर्णात्मकः प्रत्ययः, इदानीं टा इति प्रत्ययः अस्ति, आ इति अवशिष्यते, औ इति प्रत्ययः अस्ति, केवलम् औ इत्येव भवति। तत्र अजादित्वं नास्ति, किन्तु सः अच् एव। तर्हि अजादित्वन्निमित्तीकृत्य यत् कार्यं तद् केवल अज्रूपप्रत्यये न प्राप्नोति, तत्रापि भवति इति वक्तुं प्रयोजनमस्ति। अतः किं कर्तव्यम्? आदिग्रहणं सूत्रे कर्तव्यम्। एतत् सूत्रम् अपेक्षितम् इति। यस्मिन् विधिस्तदादावल्ग्रहणे इति एका परिभाषा। तत् किं करोति? यत्र विशेष्यं विशेषणं वा सप्तम्यन्तेन भवति तत्र तदादिविधिं करोति। येन विधिस्तदन्तस्य इति एका परिभाषा अस्ति। विशेषणं तदन्तस्य संज्ञा स्यादिति, परन्तु तस्य अपवादभूता एषा परिभाषा। सप्तम्यन्तं विशेषणं विशेष्यम् उभयमपि अस्ति चेत् तदन्त न भवति, किन्तु तदादिर्भवति। अतः अत्र अजन्त इति नोच्यते, अजादि इति उच्यते। अजादित्वञ्च केवल अचि न प्राप्नोति, अतः तत्र आदिर्निटुडवः इति सूत्रस्य आदिर्निटुडवः न क्षन्तव्यः, आद्यन्त किम् आद्यन्तवदेकस्मिन् इति सूत्रस्य अपेक्षा वर्तते इति कथयति। वक्षति यस्मिन् विधिस्तदादावल्ग्रहणे इति तस्मिन् क्रियमाणे अचिष्णुधातुब्रुवाञ्योर्यङ्वङौ इहैव स्यात्। श्रियः भुवः। अत्र वर्तमानः शस् अथवा जस् प्रत्ययः सः असु इति वर्तते, अजादिः। परन्तु श्रियौ भुवौ इत्यत्र न स्यात्, यतोहि अत्र औ इति प्रत्ययः अजादिर्नास्ति, अच् एव वर्तते। अतः अत्र न स्यात् इति प्रश्नः। अनन्तरं पुनः अजाद्याट्त्वे प्रयोजनम् इति पुनर्वदति। अजाद्याट्त्वे प्रयोजनमित्युक्ते धातुषु इदं कार्यं वदन्नस्ति। लुङ् लङ् लृङ् षडुदात्तः आडजादीनाम् इति सूत्रद्वयं वर्तते। यथा अगच्छत् इति रूपं खलु क्रियते। अगच्छत् इत्यत्र गमधातोः लङ् लकारे अडागमः भवति। लुङ् लङ् लृङ् षडुदात्तः इत्यनेन अडागमः भवति। तदेव यदि धातुः अजादिर्भवति तर्हि आडागमः विधीयते। यथा ऐधिष्ट इति रूपसिद्धौ अजादिधातुः एधधातुः अजादिः इति कृत्वा किं क्रियते? इडा तत्र आडागमः क्रियते। आटश्च इति वृद्धिर्भवति, ऐदिष्ट इत्यादि रूपाणि भवन्ति। अतः अत्र तद्वदिदानीम् आडजादीनां यहैव स्यात्, ऐक्षिष्ट ऐहिष्ट इति। अत्र सर्वत्र अजादिः धातुर्वर्तते, अच् नास्ति धातुः, अजादिः वर्तते। इह न स्यात्, कुत्र न स्यात्? अध्यैष्ट इत्यत्र न स्यात्। अध्यैष्ट इत्यत्र इङ् अध्ययने इति धातुः,
केवलम् इ इति धातुभागः। इ इति अच् वर्तते, न तु अजादिः। अजादिः इति वक्तव्यं चेत् अपरः कश्चन वर्णः अपेक्षितः। अतः अजादित्वाभावादत्र आट् न स्यात् इति पुनरेकः क्लेशः। इति पञ्चकैः किम् उदाहरणपञ्चकैः आदिग्रहणस्य अपेक्षा अस्ति इति आदौ उपपादनं कृतम्। इतः परं किं करोति? अन्तग्रहणस्य किं प्रयोजनमस्ति इति पृच्छति। अथ अन्तवत्वे कानि प्रयोजनानि? आदित्वे प्रयोजनानि उक्तानि पञ्चाः, अन्तत्वे कानि प्रयोजनानि इति पृष्टे अन्तवद् किम् अन्तवद्विवचनान्तप्रगृह्यत्वे प्रयोजनं। भवः अन्तवत्वे कुत्र प्रयोजनम् इति प्रश्ने ईदूदे द्विवचनं प्रगृह्यम् इहैव स्यात् इति अस्माभिः पठितम्। एकस्यापि ईदूदन्तत्वं द्विवचनान्तत्वम् आगन्तव्यमित्युक्ते ईदूदन्तद्विवचनं वक्तुम् अस्माभिः व्यपदेशिवद्भावो अपेक्षितः इति पूर्वमुक्तमासीत्। आद्यन्तवद्भावात् सिद्धम् इति अत्र उक्तमासीत्। तदेव अत्र पुनः दर्शयन्नस्ति। अन्तवद्वचनस्य किं प्रयोजनम्? अन्तवद्विवचनान्तप्रगृह्यत्वे प्रयोजनम्। ईदूदे द्विवचनं प्रगृह्यम् इहैव स्यात्। पचेते पचेथे। अत्र कः प्रत्ययः? थास् इति प्रत्ययः। तासु थासु इति प्रत्ययः। अतः वर्णद्वयापेक्षया अधिकः अस्ति। अत्र अन्यपदार्थः लभ्यते, सत्यं खलु? अतः ईदूदे दन्तम् अन्तग्रहणं कर्तुं शक्यते, परन्तु खट्वे माले अत्र ए इत्येव प्रत्ययः। अत्र किं नास्ति? एजन्तः नास्ति, तस्मात् दोषो भवति इति पृष्टमासीत्। तद् अनेन वारयितुं शक्यते। केन? आद्यन्तवदेकस्मिन् इति सूत्रेण। तस्मात् अन्तग्रहणस्य इदं प्रयोजनं खट्वे माले इति। अनन्तरम् अपरं प्रयोजनं वदति, मिदचोन्त्यात् परः प्रयोजनं। मिदचोन्त्यात् परः इति किञ्चित् परिभाषासूत्रं। किं करोति? यः आगमः मित् भवति सः अन्त्यादचः परो भवति इति वदति। अचां मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्तावयवो मिथ्यात् इति वदति। तर्हि अन्त्यादचः परो भवति इति वक्तव्यं चेत् तत्र अच् द्वयं वा अपेक्षितं खलु, न्यूनातिन्यूनम्। अयम् अन्त्यः अच् इति वक्तव्यं चेत् इतः प्राक् कश्चन अच् अपेक्षितः। यथा इदानीं ज्ञानशब्दे ज्ञानं, ज्ञाने, ज्ञानानि, ज्ञानानि इति करणकाले नपुंसकस्य झलजः इत्यनेन नुमागमः क्रियते। नुम् इति अयं मित् आगमः। मित् आगमः इति कृत्वा ज्ञान इत्यत्र यः अकारः अन्त्यः अच्, ज्ञा इत्यत्र आकारः एकः अच्, न इत्यत्र वर्तमानः अकारः अपि अच्। तर्हि तयोः अचोर्मध्ये अन्तिमः यः अच् न इत्यस्य अग्रे वर्तमानः अकारः, तस्य अग्रे आयाति अयं नुमागमः। अतः ज्ञानानि इति रूपं सिद्ध्यति। परन्तु क्वचित् तानि यानि इति कर्तव्यमस्ति। तच्छब्दस्य बहुवचनं। तत्र त इ इत्यवस्थायां, त इ इत्यवस्थायां किं भवति? त इत्यत्र एक एव अच् वर्तते। तर्हि अचां मध्ये यः अन्त्यः इति वक्तुं कुत्र अवकाशः? एक एव अच् अस्ति, अन्त्यः इति कथं वक्तुं शक्यते? न वक्तुं शक्यते। अतः अत्र इदानीं नुमागमस्य स्थितिरेव न स्यात्। निदचोन्त्यात् परः इति सूत्रे अन्त्यादचः परः इति वदति। अत्र यः अस्ति अकारः स एकाकी वर्तते, तर्हि अन्त्यः आदिः इति वक्तुं न शक्यते। तस्मादत्र इदानीं नुमागमः न प्रवर्तेत इति क्लेशः भवति। अतः किं कर्तव्यम्? अत्र अन्तादिवच्च इति, अन्तादिवच्च न क्षन्तव्यम्, आद्यन्तवदेकस्मिन् इति सूत्रं प्रवर्तनीयं। तेन आद्यन्तवद्भावेन अयं त इत्यत्र अकारः एव अन्तः अपि भवति। अचां मध्ये अन्तिमः अच् अकारः एव भवति इति प्रयोजनमस्ति। इहैव स्यात् कुण्डानि वनानि। कुण्ड इति अच् द्वयमस्ति, अतः अचां मध्ये यः अन्त्यः इति वक्तुं शक्यते। वनानि इत्यत्रापि वन इति अच् द्वयमस्ति, अतः अचां मध्ये अन्त्यः इति वक्तुं शक्यते। परन्तु तानि यानि इत्यत्र अच् एकाकी वर्तते, अचां मध्ये यः अन्त्यः इति वक्तुं न शक्यते इति क्लेशः भवति। तस्मात् किं करणीयम्? अन्तवचनं कर्तव्यम् इति प्रयोजनद्वयम् उक्तम्। तृतीयं प्रयोजनमचति अचोन्त्यादिति प्रयोजनम्। एतत् सूत्रं ज्ञायते इति भाव्यते। अचोन्त्यादिति किं वदति? टिसंज्ञां करोति। टी इत्युक्ते चायन्न, टी इति काचिदन्या संज्ञा। अचां मध्ये यः अन्त्यः, इदानीं यथा इदानीं वैदेही इति शब्दः अस्ति इति स्वीक्रियताम्।
वैदेही शब्दः अत्र वस्तुस्थित्या टिसंज्ञा न प्राप्नुयात्। इदानीं मम नाम्नि यदि कार्तिक् इति ककारान्तमस्ति इति स्वीक्रियते चेत् अकारान्तं न ककारान्तमस्ति इति स्वीक्रियते चेत् अचां मध्ये यः अन्त्यः, कः अन्त्यः? कारुतु इ इति इकारः अन्त्यः। तस्मात् परः छन्दोयः सः आदिर् यस्य, अचां मध्ये यः अन्त्यः इकारः, सः इकारः आदिः यस्य, कस्य कृते? कस्य अयम् आदिः? कार्तिक् इति ककारस्यापेक्षेयम् आदिः। अतः अचां मध्ये यः अन्त्यः इकारः, सः आदिर् यस्य, कस्य? ककारस्य, तदुभयं मिलित्वा टिसंज्ञा भवति इति अचोन्त्यादिटि इति सूत्रं वदति। अथवा इदानीं दृशत् इति पदमस्ति चेत् दृश इत्यत्र योऽयम् अकारः सः अचां मध्ये अन्तिमः अकारः, तस्मात् सः आदिर् यस्य, सः अकारः आदिः कस्य कृते? तकारस्य कृते। अतः अत् इति टिसंज्ञं प्राप्नोति। परन्तु इदानीं वैदेही शब्दे अचां मध्ये अन्त्यः, कः अन्त्यः? ईकारः अन्त्यः। सः आदिर् यस्य, वक्तुं किमपि अस्ति वा? तस्य अग्रे किमपि नास्ति, ईकारः एव अन्तिमवर्णः। अतः सः आदिर् यस्य इति पदस्य समन्वयार्थं किमपि न लभ्यते। तर्हि वैदेही शब्दे ईकारस्य टिसंज्ञा भवति वा न वा इति प्रश्नः। अपेक्षा वर्तते भवेदीकारस्य टिसंज्ञा, परन्तु अचोन्त्यादिटि इति सूत्रेण न प्राप्नोति। तदर्थं किं कर्तव्यम्? एकः अपि ईकारः एव सः आदिः अपि इति स्वीकर्तव्यम्। टिसंज्ञायां सः एव आदिरपि भवति इति अपि स्वीकृत्य टिसंज्ञा कर्तव्या। तत्र उदाहरणान्तरं दर्शयति। टितात्मनेपदानान्टेरे इति एत्वं क्रियते आत्मनेपदिषु टित्लकारेषु। अतः एधते, एधेते, एधन्ते इति सर्वम् ए इति आगच्छति। किमर्थं? तत्र इदं सूत्रं कारणं टित आत्मनेपदानां टेरे। टिसंज्ञकस्य एकारादेशः विधीयते। टिसंज्ञा कस्य भवति? प्रत्ययस्य टिसंज्ञकस्य। तर्हि त इति प्रत्ययः, त इति प्रत्ययश्चेत् टिसंज्ञा कथमागन्तुं शक्यते? न शक्यते। यतोहि त इत्यत्र अकारस्य अग्रे व्यञ्जनं किमपि नास्ति। तदेव आताम् इति प्रत्ययः इति स्वीक्रियताम्। आताम् इति प्रत्यये आकारः, आता तकारादग्रे वर्तमानः आकारः अन्तिमः अच्, सः आदिर् यस्य, कस्य कृते? मकारस्य कृते सः आदिः। तस्मात् आमु इति टिसंज्ञं भवितुमर्हति। तत्र इदानीं टितात्मनेपदानान्टेरे इति कर्तुं शक्यते। परन्तु त इति यः प्रत्ययः तत्र पुरतः व्यञ्जनवर्णः नास्ति इति कृत्वा सः आदिर् यस्य इति वक्तुं न शक्यते। अतः तत्र दोषो भवति। तदर्थम् अन्तवचनं वक्तव्यम् इति वदति। अचोन्त्यादिति प्रयोजनं टितात्मनेपदानान्टेरे इति यहैव स्यात्। कुर्वाते, कुरुवाथे, तास् प्रत्ययः अत्र थास् प्रत्ययः। एवं परन्तु कुरुते, कुर्वे इत्यत्र न स्यात्। कुर्वे इत्यत्र इट् इति प्रत्ययः, कुरुते इत्यत्र त इति प्रत्ययः। अत्र किं नास्ति? अचां मध्ये यः अन्त्यः, तस्मात् परः किम्? अचां मध्ये यः अन्त्यः सः आदिर् यस्य इत्यस्य अन्वयः भवितुं नार्हति। तस्मात् सूत्रमपेक्षितम् इति पृष्टे पुनरेकम् उदाहरणं वदति अलोन्त्यस्य प्रयोजनम् इति। अतो दीर्घो यनि सुपि च इहैव स्यात् पटाभ्यां घटाभ्यां। किमर्थं? किं वदति सूत्रम्? अदन्तात् अदन्तस्य अङ्गस्य दीर्घः स्यात् यञादौ सुपि इति वदति। सुपि च इति सूत्रम्। यञादौ प्रत्यये अदन्तस्य अङ्गस्य दीर्घः स्यात् इति वदति अतो दीर्घो यनि। अत्र कथं वक्तव्यम्? अतो दीर्घो यनि इति सूत्रे अनुवर्तमाने पूर्णं सूत्रम् अनुवर्तते। कुत्र? सुपि च इति सूत्रं प्रति। सुपि च इति सूत्रं रामाय इति रूपसिद्धौ प्रयोजनमस्ति। तत्र किं करोति? अदन्तस्य अङ्गस्य, ह्रस्व अकारान्तस्य अङ्गस्य दीर्घः भवति यञादौ सुपि इति वदति। तर्हि पट इति शब्दः, राम इति शब्दः कश्चित् एवम् अधिकवर्णयुक्तः, कार्तिक इति शब्दः, कार्तिकाय, कार्तिकाभ्यां, पश्यतु क इति ह्रस्वान्तः अस्मि, परन्तु अत्र दीर्घः भवति। कथं भवति? सुपि च इत्यनेन अदन्तस्य अङ्गस्य दीर्घः भवति। तर्हि अदन्तम् अङ्गम् अपेक्षितम्। अदन्तम् इत्यस्य कः अर्थः? अकारः अन्ते यस्य सः अदन्तः इत्यर्थः। परन्तु कश्चन विष्णुवाचकः शब्दः अ इति वर्तते इति अस्माभिर्ज्ञायते।
तस्य इदानीं भ्यां प्रत्ययः क्रियते चेत् अभ्याम् इत्यवस्थायां कथं सुपिच इति कर्तव्यम् अ इति खलु एकाकी वर्तते सः अकारान्तः नास्ति केवलम् अकारः अस्ति तस्मात् आभ्याम् इति कर्तुं न शक्येत तस्मात् इदं सूत्रम् अपेक्षितम् एतत् सूत्रमस्ति यत् तत्रापि अकारान्तत्वम् अदन्तत्वम् आनेतुं शक्यते इति तदपि प्रयोजनम् अलोन्त्यस्य प्रयोजनम् अतो दीर्घो यनिसु विचा यहैव स्यात् पटाभ्यां घटाभ्याम् आभ्याम् इत्यत्र न स्यात् तदर्थं सूत्रम् अपेक्षितं तत्रापि आभ्याम् इत्यत्रापि दीर्घो भवेत् इत्येतदर्थं सूत्रम् अपेक्षितम् येन विधिस्तदन्तत्वे प्रयोजनं पुनः भाष्यवार्तिकं प्रयोजन कथनार्थं भाष्यवार्तिकं किम् अचो यत् इहैव स्यात् अजन्ताद् धातोर्यत् प्रत्ययः विधीयते अजन्तस्य धातोर्विधीयमानः यत् प्रत्ययः चिचये जिजये इति धातोरेव स्यात् यतोहि चि इति अयम् अजन्तः धातुः जि इति अयं धातुः अजन्तः धातुः परन्तु अस्य न स्यात् कुत्स्या इङ् अध्ययने इण् गतौ अत्र अजादित्वं नास्ति अजन्तत्वं वा किमपि नास्ति केवलम् अच् एव वर्तते अतः अजन्तत्वं निमित्तीकृत्य विधीयमानः यत् प्रत्ययः केवल अज्रूपधातो न प्राप्नोति तत्र इदानीं प्राप्त्यर्थम् एतत् सूत्रम् अपेक्षितम् इति एतावत् बहूनि प्रयोजनानि उक्त्वा किं करोति अचो यत् इहैव स्यात् तस्मात् आद्यन्तवदेकस्मिन् कार्यं भवति इति अत्रापि सिद्धं भवति तस्मात् एतत् यत्किञ्चित् इदानीं पूर्वं प्रतिपादितं तत्र सर्वत्रापि कार्यसिद्ध्यर्थम् आद्यन्तपदेकस्मिन् इति इदं सूत्रं नितान्तम् अपेक्षितम् इति प्रतिपादनं करोति भाष्यकृत् तदपि कथं मन्दबुद्ध्यर्थम् इति पूर्वमेव उक्तवान् सर्वेषां कृतेन अत्र सर्वत्रापि व्यपदेशिवदेकस्मिन् इति कृत्वा कर्तुं शक्यते चिन्तयितुं शक्यते व्यपदेशिवदेकस्मिन् इति सूत्रस्य इत्यस्याः परिभाषायाः प्रवृत्तिसन्दर्भे कुरुते कुरुते इत्यत्रापि प्रवृत्तिर्भवति अनर्थके एव व्यपदेशिवद्भावः अर्थवति एव व्यपदेशिवद्भावः इति नियमः कश्चित् नास्ति कदाचित् लक्ष्यसिद्ध्यर्थं सर्वत्र प्रवृत्तिरस्ति इति विषयः परिभाषेन्दुशेखरे नागेशभट्टेन उल्लिखितः अतः व्यपदेशिवदेकस्मिन् इति परिभाषया इदं सर्वं साधयितुं शक्यमस्ति परन्तु सूत्रं तु पाणिनिना कृतमस्ति तस्य प्रयोजनानि तु अवश्यं द्रष्टव्यानि इति विचिन्त्य भाष्यकारेण एतानि प्रयोजनानि प्रतिपादितानि केषुचित् स्थानेषु एतत् प्रयोजनम् अन्यथापि साधयितुं शक्यमिति कैयटेन उल्लेखः कृतः अस्ति द्रष्टुं शक्यते बहुषु स्थानेषु कैयटः अत्रैव एकं द्रष्टव्यं चेत् स्वस्य च रूपस्य इति नानुवर्तते इति प्रयोजनत्वेन उपन्यासः कस्य एतद् यस्मिन् विधिस्तदादावल्ग्रहणे इत्यत्र येन विधिस्तदन्तस्य इत्येव अनुवर्तते न तु स्वस्य च रूपस्य इति रूपेण तत् किञ्चित् एवमेव सर्वत्रापि किमपि किमपि तु परिहारः भवितुमर्हति इति कैयटः तत्र निरूपणं कुर्वन्नेव गच्छति प्रतिपदं परन्तु यस्य तु ज्ञानं साधु न भवितुमर्हति सूत्राभावे तदर्थमिदं सूत्रम् एतेन सूत्रेण सध्यं कार्यं तु अवश्यम् अपेक्षितं सूत्रेण कोऽपि दोषस्तु न भवति अतः सूत्रम् अपेक्षितमेव इति स्थापितं भाष्यकारेण अस्तु एतावता आद्यन्तवदेकस्मिन् इति सूत्रं समाप्यते इतः परं तरप्तमपोघः इति घसंज्ञाविधायकं सूत्रम् आरप्स्यते